यो मंगलानां च मंगलम् देवतं देवतानां च भूतानां यतः सर्वाणि भूतानि भवन्त्यादिवागमे यस्मिन् च प्रलयं यान्ति पुनरेवैवश्चये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं ते श्रुतपावयावहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिरिपरिगीतानि तानि वक्ष्यामि भूतये बुद्धिगचयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिर्विज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोषादिताङ्गं पुण्योपीतं पुण्डरीकाय विष्णुं वन्दे सर्वलोकैकनाथं विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् एकरूपदैत्यान्तं नमामि पुरुषोत्तमम् दिव्यनामस्तोत्रमहामन्त्रस्य अनुष्टुप्तं श्रीमन्नारायणो देवता पीतर्थे नामपारायणे श्री वासुदेवाय विष्णुर्वषट्कारो भूतभव्यपदप्रभो भूतकृद्भूतभूतभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमन्तमः अप्रमेयो देशेशः पद्मनाभो मरप्रभो विश्वकर्मा मनस्पष्टा कविष्टस्तविनो ध्रुवः